रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः कालः क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावद् वित्तोपार्जनसक्तः तावन्निजपरिवारो रकतः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशं मिथ्यामायामोहावेशम् एतन्मांसवसादिविकारं मनसि विचारय वारं वारम् कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् ध्येयं गीतानामसस्रं ध्येयं श्रीपतिः
गच्छति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्या पुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम्। दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः काल क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावत् वित्तोपार्जनसक्तः तावन्निजपरिवारो रकतः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेश काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढ उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेश
विचारय वारं वारम् कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् ध्येयं गीतानामसस्रम् ध्येयं श्रीपतिरुपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तम् यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये सुखतः क्रियते रामाभोग पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्यापुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दमनम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः काल क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावत् वित्तोपार्जनसक्तः तावन्निजपरिवारो रकतः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेश काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढ उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणः
पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशं मिथ्यामाया मोहावेशम् एतन्मांसवसादिविकारं मनसि विचारय वारं वारम् कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् ध्येयं गीतानामसस्रं ध्येयं श्रीपतिरुपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तम् यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये सुखतः क्रियते रामाभोग पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्यापुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः काल क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्नेवह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावत् वित्तोपार्जनसक्तः तावन्निजपरिवारो रकतः पश्चात्
जटिलो मुण्डीलुञ्चितकेश काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति मूढ उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशं मिथ्यामाया मोहावेशम् एतन्मांसवसादिविकारं मनसि विचारय वारं वारम् कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् ध्येयं गीतानामसस्रं ध्येयं श्रीपतिरुपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तम् यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये सुखतः क्रियते रामाभोग पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्यापुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम् दिनमपि रजनी सायं प्रातः
शिशिरवसन्तो पुनरायातः काल क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावद् वित्तोपार्जनसक्तः तावन्निजपरिवारो रततः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढम् उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशं मिथ्यामायामोहावेशम् एतन्मांसवसादिविकारं मनसि विचारय वारं वारम् कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् ध्येयं गीतानामसस्रं ध्येयं श्रीपतिरुपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तम् यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायो देहापाये
पचति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्या पुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः काल क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावत् वित्तोपार्जनसक्तः तावन्निजपरिवारो रकतः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशं
भजति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम्। दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः काल क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावत् वित्तोपार्जनसक्तः तावन्निजपरिवारो रततः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशः
प्रसङ्गे चित्तं देयं दीनजनाय च वित्तम् यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये सुखतः क्रियते रामा भोग पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्यापुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः काल क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावद् वित्तोपार्जनसक्तः तावन्निजपरिवारो रततः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढ उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमः किं कुरुते चर्चाम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः
निराशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशं मिथ्यामायामोहावेशम् एतन्मांसवसादिविकारं मनसि विचारय वारं वारम् कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् ध्येयं गीतानामसस्रं ध्येयं श्रीपतिरूपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तम् यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये सुखतः क्रियते रामाभोग पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् रथ्याचरपटविरचितकण्ठ पुण्यापुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रं सम्पूर्णम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः कालः क्रीडति गच्छत्यायु तदपि न मुञ्चत्याशावायु भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे न हि रक्षति डुक्रिं करणे अग्ने वह्निः पृष्ठे भानुरात्रो चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः यावत् वित्तोपार्जनसक्तः तावन्निजपरिवारो रततः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढ उदरनिमित्तं बहुकृतशोकः भगवद्गीता किञ्चिदधीता
गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः नारीस्तनभरनाभिनिवेशं मिथ्यामाया मोहावेशम् एतन्मांसवसादिविकारं मनसि विचारय वारं वारम् कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् ध्येयं गीतानामसस्रं ध्येयं श्रीपतिरुपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तम् यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये सुखतः क्रियते रामाभोग पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् रथ्याचरपटविरचितकन्थ पुण्यापुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिकास्तोत्रम्